श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये। सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः। न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेति तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात्। स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मना। शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं
पडुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय शुचेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मण सर्वकामप्रदायकम् श्री स्वर्णाकर्षण भैरवस्तोत्रम् श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमं तत् केनोक्तं पुरा स्तोत्रं
शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम। पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः। इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन्महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये। सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम्। अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं। महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः। न वक्तव्यं निराचारे हि पुत्राय च सर्वथा। शुचे गुरुभक्ताय शुचयेऽपि तपस्विने। महाभैरवभक्ताय सेविते निर्धनाय च। निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात्। स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः। शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम। पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः। इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं
न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेति तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निज भक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मना शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निज भक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः
इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम् तत् केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेति तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मना शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम् तत् केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकम्
निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मण सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकम् दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेति तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं
स्तोत्रमनुत्तमम् तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन्महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मण सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम् तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि
शिवात्मना शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात्। स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं
सर्वसम्पत्तिदायकम् दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकम् महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मना शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम् श्रीस्वर्णाकर्षण भैरवस्तोत्रम् श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम् तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्
श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेति तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मना। शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर
भयहारकम् अष्टैश्वर्यप्रदं नृणां पराजय विनाशनम् महाकान्तिप्रदं चैव सोमसौन्दर्यदायकम् महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय शुचेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मण सर्वकामप्रदायकम् श्री स्वर्णाकर्षण भैरवस्तोत्रम् श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम् तत् केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकम् दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजय विनाशनम् महाकान्तिप्रदं चैव सोमसौन्दर्यदायकम् महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा
श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन्महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय शुचेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मण सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा
भक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मना शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम्। तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम्? तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर। श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजय विनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय शुचेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम्। श्रीस्वर्णाकर्षण भैरवस्तोत्रम्। श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्य पराक्रम पूर्वमुक्तस्त्वया मन्त्रं भै
श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेति तपस्विने महाभैरव भक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्मविष्णु शिवात्मना शृणुष्व ब्रूहितो ब्रह्मन् सर्वकामप्रदायकम् श्रीस्वर्णाकर्षण भैरवस्तोत्रम् श्रीमार्कण्डेय उवाच भगवन् प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमम् तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर श्रीनन्दिकेश्वर उवाच इदं ब्रह्मन् महाभाग लोकानामुपकारक स्तोत्रं वटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकं दारिद्र्यशमनं पुंसामापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचे गुरुभक्ताय
भक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतत् भैरवस्य ब्रह्म विष्णु शिवात्मनः शृणुष्व